वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां सर्वेभ्यः हार्दं स्वागतं समर्पयामः। मम नाम जय रामकृष्णः इति तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरणविभागे आचार्योऽस्मि। सम्प्रति लघुशब्देन्दुशेखरं समाश्रित्य स्त्रीप्रत्ययप्रकरणे अविभावप्रकरणे च पाठ्यक्रमः वर्तते। दशमे पत्रे तत्र अविभावप्रकरणे अव्ययं विभक्ति इति सूत्रं तथा प्रथमानिर्दिष्टं समसर्जनम् इति सूत्रञ्च अर्थात् सूत्रद्वयम् आश्रित्य अद्यतनपाठः प्रचलिष्यति। तत्र अस्य पाठस्य मुख्याः अंशाः भवन्ति यथा प्रस्तावना, उपोद्घातः, अव्ययं विभक्ति इत्यादि सूत्रार्थविचारः, प्रथमानिर्दिष्टं समासविसर्जनमिति सूत्रार्थविचारः, अन्ते पाठस्य सारः। अतीते पाठे सः सुपा इति सूत्रार्थः विचारितः। तत्र सः इति योगः विभज्यते इत्युक्तं तत्र योगविभागस्य प्रयोजनं सूत्रे एकत्वस्य विवक्षा क्रियते। नाम सुप् इति पदम् अनुवर्तते, एवं सुपा इति पदं प्रकृतसूत्रे श्रूयते। उभयत्रापि एकत्वस्य विवक्षा क्रियते इति कैयटस्य आशयः। तस्य कैयटाशयस्य निराकरणं च प्रदर्शितं। तदनन्तरं सुपो धातुप्रातिपदिकयोः इति सूत्रार्थविचारः, अवयवद्वारकसामर्थ्येऽपि समासः अङ्गीक्रियते इत्यंशः सप्रमाणं निरूपितः। ततः इवेन समासो विभक्तिलोपश्च इति वार्तिकविचारः सम्पन्नः। ततः पश्चात् अव्ययीभावः इति सूत्रस्य विचारः सम्पन्नः। अन्ते पाठस्य सारोऽपि तत्र वर्णितः वर्तते। सम्प्रति अस्मिन् पाठे अव्ययं विभक्ति इत्यादि सूत्रस्य लघुव्याख्यानम्, अव्ययम् इति योगविभागे दीक्षितादिमतनिराकरणं, प्रथमानिर्दिष्टं समासोपसर्जनम् इति सूत्रस्य लघुव्याख्यानं, सूत्रे अस्मिन् समासपदं समासविधायकशास्त्रपरम् इति निरूपणं, ततः राजकुमारीश्रितः इत्यत्र कुमारी शब्दस्य पोर्निपातापत्तिवारणं, पूर्वकायः इत्यादौ पूर्वादीन उपसर्जनत्वशङ्का तन्निराकरणं, तत्र प्रसङ्गात् सहयुक्ते अप्रधाने इति सूत्रार्थचर्चा इत्येवमाद्याः अंशाः अस्मिन् पाठे विचारयिष्यन्ते। तत्र आदौ अव्ययं विभक्ति इत्यादि सूत्रस्य लघुव्याख्यानम्। अष्टाध्याय्यां द्वितीये अध्याये प्रथमे पादे षष्ठं सूत्रमिदं अव्ययं विभक्ति समीप समृद्धि वृद्ध्यर्थाभावात्यया सम्प्रति शब्द प्रादुर्भाव पश्चाद्यधानपूर्वयोगबद्ध सादृश्य संपत्ति साकल्यान्त वचनेषु इति। अत्र द्विपदं सूत्रमिदं अव्ययम् इत्येकं पदं, ततः विभक्ति समीप इत्यादि द्वितीयं पदं। विभक्तिश्च समीपञ्च समृद्धिश्च वृद्धिश्च अर्थाभावश्च अत्ययश्च असम्प्रति च शब्द प्रादुर्भावश्च पश्चाच्च यथा च आनुपूर्व्यञ्च यौगपद्यञ्च सादृश्यञ्च संपत्तिश्च साकल्यञ्च अन्तञ्च विभक्ति समीप समृद्ध्यर्थाभावात्यया संप्रति शब्द प्रादुर्भाव पश्चाद्यथानुपूर्व यौगपद्य सादृश्य संपत्ति साकल्यान्तानि तेषां वचनानि समेव तेषु इत्येवं रीत्या विग्रहः क्रियते। अत्र आदौ द्वन्द्वसमासः कृतः, तदनन्तरं षष्ठी तत्पुरुषः, नाम साकल्यान्तानां वचनानि इत्येवं रीत्या षष्ठी तत्पुरुषः। द्वन्द्वान्ते श्रूयमाणः वचनशब्दः प्रत्येकमपि सम्बध्यते। तथा च सामीपे अर्थे वचनशब्दः अत्र अर्थपरः। सामीपे अर्थे, समृद्ध्यर्थे, वृद्ध्यर्थे, अर्थाभावीत्यर्थे इत्येवं रीत्या अर्थः वक्तव्यः भवति। अस्मिन् सूत्रे नाम अव्ययविभक्ति इत्यादि सूत्रे समर्थः पदविधिः इति परिभाषा उपतिष्ठते। सः सुपा अव्ययी भावः इति सूत्रद्वयम् अत्र अधिक्रियते। एवं स्थिते अव्ययम् इति योगविभागः अत्र क्रियते। द्विपदात्मके अस्मिन् सूत्रे आद्यं पदं भवति अव्ययम् इति, तत्र योगविभागत्वेन अव्ययमिति पृथक् सूत्रं स्वीक्रियते। सूत्रार्थः एवं भवति अव्ययं समर्थेन सह समस्यते सः अव्ययी भावः। एतावनेव सूत्रार्थः। अव्ययं
समर्थेन इत्युक्ते समर्थपरिभाषायाः प्रवृत्त्या एवं प्राक्कडाराः समास इत्यधिकारस्य प्रवृत्त्या अव्ययं समर्थेन सह समस्यते स अव्ययीभावः इति सूत्रार्थः लभ्यते। अत्र शेखरकाराः योगो विभज्यत इति भाष्ये तु इदन्न दृश्यते अपदिशम् इत्यादि मान्तानां स्वरादिपाठादव्ययत्वम् अपदिशेन इत्यादि तु चिन्त्यमेव इत्यन्ये। नाम शेखरकाराणाम् अयम् आशयः अव्ययम् इति योगो विभज्यते इति कौमुद्यां दीक्षितमहाशयैः उक्तम्। योगविभागस्य प्रयोजनं किम् इत्युक्ते अपदिशम् इत्यादीनां मान्तानाम् अव्ययत्वं तत्र सिद्ध्यति एवं तत्र छन्दस्यपि क्वचति इत्येवं रीत्या। किन्तु अपदिशम् इत्यादि मान्तानि यानि पदानि सन्ति तेषाम् अव्ययत्वसिद्ध्यर्थं दिशयोः मध्ये अपदिशम् अथवा दिशोः मध्ये अपदिशम् इत्येतत् सिद्ध्यर्थमिदं तु नावश्यकम्। कुतः इत्युक्ते अपदिशम् इत्यादीनां निपातानां स्वरादिगणे पाठः वर्तते। तेन स्वरादिनिपातमव्ययम् इति सूत्रेणैव तत्र अव्ययसंज्ञा साधयितुं शक्यते इति हेतोः योगविभागस्य आवश्यकता नास्ति। सत्यं तर्हि अपदिशेन इत्येतत् सिद्ध्यर्थम् इत्युक्ते भोः अपदिशेन इत्यादयः प्रयोगाः नैव साधवः। तर्हि किमर्थमिदं योगविभागः आश्रयणीयः इत्युक्ते अपदिशम् इत्यादीनां सिद्ध्यर्थं तत्तु स्वरादिगणे पाठादेव सिद्ध्यति इति योगविभागः भाष्ये तु अयं योगविभागः न दृश्यते एव इति शेखरकाराणाम् आशयः। एतावता एतत् सूत्रार्थः सम्पन्नः। शेखरे एतत् सूत्रसम्बद्धतया एतावान् विचारः वर्तते। योगविभागः कृतः किन्तु योगविभागस्य आवश्यकता नास्ति इति शेखरकाराणाम् आशयस्य सारः। तदनन्तरं प्रथमानिर्दिष्टं समासोपसर्जनम् इति सूत्रस्य लघुव्याख्यानम्। अष्टाध्याय्यां प्रथमाध्यायस्य द्वितीये पादे तममिदं सूत्रं प्रथमानिर्दिष्टं समासोपसर्जनम् इति। प्रथमानिर्दिष्टं समासे उपसर्जनं त्रिपदं सूत्रमिदम्। प्रथमानिर्दिष्टम् इत्यत्र प्रथमया निर्दिष्टम् इति तृतीया तत्पुरुषसमासः। प्रथमया निर्दिष्टं प्रथमानिर्दिष्टं प्रथमया इत्युक्ते प्रथमा विभक्त्या इत्यर्थः। उपसर्जनसंज्ञा विधायकमिदं सूत्रम्। अनेन सूत्रेण किं कार्यं विधीयते इत्युक्ते उपसर्जनसंज्ञा। समासपदं प्रथमानिर्दिष्टं समास उपसर्जनम् इत्यत्र समासपदं श्रूयते किल तत्र समासविधायकशास्त्रपरं समासविधायकं यत् शास्त्रं नाम सूत्रं कदाचित् वार्तिकं वा तत्परम् इत्यर्थः। अन्यथा चिकीर्षिते समासे जाग्रते श्रूयतां समासपदं सूत्रे श्रूयते समासपदस्य समासः इति यथाश्रुतमर्थः स्वीक्रियते चेत् चिकीर्षिते समासे यत् सूत्रम् एवं वर्तते चिकीर्षिते समासे यत् प्रथमान्तम् इत्यर्थः स्यात्। तथा च कृष्णं श्रितः इति वर्तते। वस्तुतः द्वितीया श्रितातीत इत्यादिना सूत्रेण कृष्ण इति शब्दस्य पूर्णिपातः भवति। कुतः समासविधायकं शास्त्रम् इत्युक्ते द्वितीया श्रितातीत इत्यादि सूत्रम्। अस्मिन् सूत्रे प्रथमविभक्त्यन्तं पदं किं द्वितीया इति पदं। तादृशद्वितीयान्तं लक्ष्ये किं वर्तते कृष्णम् इति पदं। तस्य पूर्णिपातः क्रियते इति अस्माकम् अभीष्टमिदं। किन्तु यदि समासपदं समासविधायकशास्त्रपरम् इति नास्ति केवलं समास इत्युच्यते चेत् तर्हि कृष्णश्रितः इत्यत्र श्रितः इति प्रथमानिर्दिष्टत्वेन तस्य उपसर्जनत्वे तस्यापि पूर्णिपातः स्यात्। तेन श्रितशब्दस्य पूर्णिपातापत्तिः। अतः एतादृशस्य दोषस्य वारणाय अस्मिन् सूत्रे समास इति पदं समासविधायकशास्त्रपरम् इति उच्यते चेत् समासविधायकशास्त्रं नाम द्वितीया भक्ति इत्यादि सूत्रम्। तस्मिन् सूत्रे प्रथमविभक्त्यन्तं पदम् इत्युक्ते द्वितीया इति पदं। तादृशं द्वितीयान्तं कृष्णं तस्यैव पूर्णिपातः अत्र भवति। समासे
यः प्रथमान्तःशब्दः इत्यर्थस्तु नास्ति इति हेतोः प्रागुक्तः दोषः वार्यते। अत्र शेखरकाराः ननु समासगते अन्तर्वर्तिविभक्त्याश्रये प्रथमान्तत्वे आश्रीयमाणे कष्टश्रितादौ श्रितस्य पूर्वनिपातापत्तिः निर्दिष्टपदञ्च व्यर्थम् अतः समासशास्त्रे इति समाससंज्ञाविधायके शास्त्रे इत्यर्थः। नाम एतावत्पर्यन्तं लघुव्याख्याने अस्माभिः नाम स्थूलतया यः आशयः प्रदर्शितः तत्तु नागेशस्य मुखात् अयमर्थः आगतः। प्रश्नः अत्र कथम् इत्युक्ते ननु भोः समासगते अन्तर्वर्तिविभक्त्याश्रये नाम सूत्रं यथा तथं स्वीक्रियते चेत् प्रथमानिर्दिष्टं समासवर्जनं नाम समासगत अन्तर्वर्तिविभक्त्यन्तं यत् प्रथमान्तम् इति स्वीक्रियते चेत् पूर्वमया उक्तया रीत्या कृष्णश्रितः इत्यत्र श्रित इति आश्रीयमाणे कष्टश्रितादौ अत्र तु कष्टं श्रितः कष्टश्रितः इति उदाहरणं स्वीकृतं। श्रितस्य पूर्वनिपातापत्तिः अस्माभिस्तु पूर्वं कृष्णश्रितः इत्यत्र श्रितस्य पूर्वनिपातापत्तिः इत्युक्तं नागेशोपाधेयस्तु कष्टश्रितः इत्यादौ श्रितस्य पूर्वनिपातापत्तिः निर्दिष्टपदञ्च व्यर्थं तथा च निर्दिष्टं नाम उच्चारितम् इत्यर्थः तत्पदञ्च अनावश्यकमेव किल इति शङ्कायां तन्निवृत्तये इदं तत्र दीक्षितमहाशयैः उक्तं किमिति अत्र समासपदं समासशास्त्रपरं तथा च समाससंज्ञाविधायके शास्त्रे इत्यर्थः। अतः कृष्णश्रितः इति यः समासः वर्तते तत्र प्रथमभक्त्यन्तमित्यर्थो न किन्तु तत्र समासविधायकं शास्त्रं यद्वर्तते द्वितीयाभक्ति इत्यादि शास्त्रं तत्र प्रथमाविभक्त्यन्ते यत् पदं तस्य उपसर्जनसंज्ञा तस्य पूर्वनिपातहेतोः न दोषः इति अत्र नागेशोपाध्यायस्य आशयः। अत्र स्थूलतः अर्थस्तु वर्णितः इतः परं किञ्चित् विशिष्य अर्थविचारः क्रियते। न च राज्ञः कुमारीं श्रितः राजकुमारी श्रितः इत्यत्र द्वितीयाश्रित इति सूत्रे प्रथमानिर्दिष्टत्वेन कुमारी शब्दस्य पूर्वनिपातापत्तिरिति वाच्यम्। अप्रधानमुपसर्जनम् इति शास्त्रान्तरोक्तमहासंज्ञाकरणेन अस्य तदर्थकतया समासशास्त्रे प्रथमानिर्दिष्टम् अप्रधानत्वसमानाधिकरणो उपसर्जनपदवत् इति वाच्यार्थे निष्पन्ने अप्रधानत्वस्य ससम्बन्धिकत्वात् यं प्रति यदप्रधानं तं प्रति तत् उपसर्जनम् इत्यवगतेः अदोषात् इति भाष्येणैव समाधानात् प्रकृते च राजनिरूपितम् अप्राधान्यं कुमार्याः इति तदपेक्षः अस्य पूर्वनिपातः इति। नाम राजकुमारी श्रितः इत्यत्र कुमारी शब्दस्य उपसर्जनसंज्ञामाश्रित्य पूर्वनिपातापत्तिः इति शङ्कायाः समाधानार्थं शेखरकारस्य ग्रन्थः प्रवृत्तः। इदानीं पङ्क्त्यर्थः विचारयिष्यते। नागेशाशयः भाष्यारूढः। एतावत्पर्यन्तं राजकुमारी श्रितः इत्यत्र कुमारी शब्दस्य उपसर्जनसंज्ञायां पूर्वनिपातापत्तिः इति यः आक्षेपः कृतः तस्य आक्षेपस्य यत् समाधानमुक्तं शेखरकारैः नागेशोपाध्यायैः स च आशयः भाष्यारूढः। भाष्ये सः आशयः सुष्ठु लभ्यते। कथम् इति चेत् भाष्ये एवं रीत्या अस्ति यस्य विधौ प्रथमानिर्देशः क्रियते ततो अन्यत्रापि तस्य उपसर्जनसंज्ञा प्राप्नोति। राज्ञः कुमारीं राजकुमारीं श्रितः श्रितादिसमासे द्वितीयान्तं प्रथमानिर्दिष्टं तस्य षष्ठीसमासेऽप्युपसर्जनसंज्ञा प्राप्नोति इति आदौ शङ्का। सैव शङ्का अत्रापि प्रदर्शिता। पुनः पश्यन्तु यस्य विधौ प्रथमानिर्देशः क्रियते यस्य विधौ नाम द्वितीयाश्रितातीतपतितगतात्यस्तप्राप्तापन्नैः इति विधौ प्रथमानिर्देशः नाम प्रथमाविभक्त्यन्तेन निर्देशः नाम द्वितीया इति पदं तत्र प्रथमाविभक्त्यन्तं
ततः अन्यत्रापि नाम यत् प्रथमाविभक्त्यन्तं पदं नास्ति अस्मिन् सूत्रे किं पदं प्रथमाविभक्त्यन्तं नास्ति श्रितातीतपतितगतात्यस्ता प्राप्ता प्रथमाविभक्त्यन्तं नास्ति ततो अन्यत्रापि इत्युक्ते तत्रापि प्रकृतसूत्रेण उपसर्जनसंज्ञा प्राप्नोति पूर्वमुक्तं किल नाम कष्टश्रितः इत्यत्र श्रितशब्दस्य उपसर्जनसंज्ञा एवं पूर्वनिपातस्य प्राप्नोति इति शङ्का भाष्येऽपि दर्शिता तत्र यथा राज्ञः कुमारीं श्रितः राजकुमारी श्रितः इति तत्र उक्तं जाग्रते पश्यन्तु तत्र विग्रहवाक्यप्रदर्शनं द्वेधा क्रियते उदाहरणार्थं राजपुरुषमानया इति प्रयोगः वर्तते साधारणतया किं क्रियते राज्ञः पुरुषः राजपुरुषः प्रथमभक्त्यन्तेन परिसमाप्य अनन्तरं तम् आनया इत्येवं बहूनाम् एवं रीत्या अनुभवः वर्तते नाम प्रथमाविभक्त्यन्तेन विग्रहः इति किन्तु परिनिष्ठितविभक्त्या तत्समासः इत्यपि कश्चन पक्षः वर्तते यथा पूर्वोक्त राजपुरुषमानया इत्यत्र राज्ञः पुरुषं राजपुरुषं द्वितीयाविभक्त्यन्तं कुतः परिनिष्ठितविभक्त्या इत्युक्ते वाक्ये पदं यथा दृश्यते समस्तपदं तदनुसारेण विग्रहः राजपुरुषम् इति पदं श्रूयते राज्ञः पुरुषः राजपुरुषः तं राजपुरुषम् इत्येकः पक्षः तथा न राज्ञः पुरुषं राजपुरुषं परिनिष्ठितविभक्त्या समासः क्रियते प्रकृते तद्वत् राज्ञः कुमारीं राजकुमारीम् इति परिनिष्ठितविभक्त्या षष्ठी तत्पुरुषसमासः क्रियते तदनन्तरं राजकुमारीं श्रितः इति विग्रहे द्वितीया तत्पुरुषसमासः स्वीक्रियते अत्र जाग्रते श्रूयतां द्वितीयाश्रितातीत इति सूत्रे प्रथमाविभक्त्यन्तं पदं किं द्वितीया इति पदं लक्ष्ये प्रकृतलक्ष्ये तादृशं द्वितीयान्तं कुमारीं तत्र यथा कष्टम् इति द्वितीयान्तं कृष्णम् इति द्वितीयान्तं तद्वत् प्रकृते उदाहरणे राजकुमारी श्रुतः इत्यत्र कुमारीम् इति द्वितीयाविभक्त्यन्तं तस्य उपसर्जनसंज्ञायाम् अत्र दोषः कः इत्युक्ते उपसर्जनसंज्ञा वर्तते नाम राज्ञः कुमारी राजकुमारी इति वर्तते इदानीं प्रथमानिर्दिष्टं समास उपसर्जनमिति सूत्रेण उपसर्जनसंज्ञायाम् अत्र ह्रस्वः प्राप्नोति इत्येवं रीत्या नाम गोस्त्रीयसूत्रेण ह्रस्वः प्राप्नोति समाधानमुक्तं सिद्धमेतत् नाम अस्य दोषस्य निवारणं सिद्धं दोषः कोऽपि नास्ति कथं चेत् यस्य विधौ यत् प्रथमानिर्दिष्टं तं प्रति तत् उपसर्जनसंज्ञं भवति इति वक्तव्यम् इति अतः कुमारी शब्दस्य न उपसर्जनसंज्ञा नापि ह्रस्वः इति भोः एवं रीत्या समन्वयः क्रियते चेत् नाम कुमारी शब्दस्य उपसर्जनसंज्ञावारणार्थं यस्य विधौ यं प्रति यदुपसर्जनं तं प्रति तत् उपसर्जनम् इत्येवं रीत्या अर्थः उच्यते चेत् पूर्वकायः इत्यादीनां रूपाणाम् असिद्ध्यापत्तिः कथं न चैवं पूर्वकायाद्यसिद्धिः कायनिरूपिता प्राधान्यस्य पूर्वपदार्थे अभावात् इति वाच्यं समासशास्त्रस्थ प्रथमानिर्दिष्टशब्दगत अप्राधान्यस्य आश्रयणेन अदोषात् समासशास्त्रे यं प्रति यदप्रधानं तं प्रति तत् उपसर्जनम् इत्यर्थात् भवति च श्रितादीन् प्रति द्वितीयान्तं तथा सहयुक्ततृतीयान्तार्थस्य शाब्दगुणाद्यन्वयित्वाभावरूप अप्राधान्येऽपि तत् समभिव्याहृत प्रथमान्ताद्यर्थे तदधीनरूप अप्राधान्य प्रतीतेः अतएव समकक्षयोरपि एकस्य परेण सह आगन्तव्यम् इत्युक्ते दुःखं दृश्यते इति कः आशयः चेत् अत्र प्रश्नः एवं नाम नन्वेवं नाम उपसर्जनत्वस्य अप्राधान्य सामानाधिकरणं स्वीक्रियते चेत् पूर्वकायः इति न सिद्ध्येत् कथं
पूर्वशब्दे कायनिरूपित अप्राधान्यमेव वर्तते। नाम पूर्वं कायस्य पूर्वकायः नाम पूर्वशब्दार्थः प्रधानः। किमपेक्षया कस्य अपेक्षया इत्युक्ते कायार्थापेक्षया, कायशब्दार्थापेक्षया। तथा च पूर्वशब्दे कायनिरूपित अपराधान्यमेव वर्तते, न तु प्रथमान्तपदजन्यबोधविषयताश्रयत्व सामानाधिकरण्य अपराधान समानाधिकरण अपराधान्यम्। इदानीं कृष्णं श्रितः, कष्टं श्रितः, राजकुमारीं श्रितः इत्यादिषु स्थलेषु प्रथमान्तपदजन्यबोधविषयताश्रयत्व सामानाधिकरण अपराधान्यं तत्र वर्तते। किन्तु प्रकृते तु षष्ठ्यन्तम् इदं वर्तते, पूर्वं कायस्य इति। तथा च षष्ठ्यन्तपदजन्यबोधविषयः अत्र वर्तते इति हेतोः प्रथमान्तपदजन्यबोधविषयताश्रयत्व सामानाधिकरण्य रूप अपराधान् नास्ति, तथा उपसर्जनसंज्ञा न स्यात् इति दोषः। समाधानोच्यते लौकिकं साहित्यानुयोगित्वरूपम् अपराधान्यम् अत्र आश्रीयते। भोः प्रथमानिर्दिष्टं समासोपसर्जनम् इत्यत्र उपसर्जनं नाम कीदृशम् उपसर्जनम्? उपसर्जनम् अपराधान। लौकिकं साहित्य अनुयोगित्वरूपम् अपराधान्यम् आश्रीयते नाम अपराधान्यम् अनुयोगित्वरूपम् अपराधान्यं। यथा तेन पूर्वशब्दस्य पूर्वनिपातता साधयितुं शक्या। कुतः इत्युक्ते अत्र कायशब्दार्थापेक्षया अपराधान्यं पूर्वशब्दार्थे वर्तते इति हेतोः। अनन्तरं समासशास्त्रे यं प्रति इत्युक्ते श्रितादिकं पदं प्रति यत् कुमार्यादिपदं तं प्रति नाम श्रितादिकं पदं प्रति तत् कुमार्यादि उपसर्जनं। श्रितादीन् प्रति द्वितीयान्तं कुमारी इत्यादि। तथा नाम लौकिकम् अप्रधानम् अत्र भवति, अपराधान्यं भवति इत्यर्थः। इदानीम् अत्र प्रसङ्गात् सहयुक्ते अप्रधाने इति सूत्रार्थः विवरणीयः अस्ति। पुत्रेण स आगतः पिता इत्युदाहरणं। पुत्रेण इत्यत्र तृतीया विभक्ति श्रूयते। कथम् इत्युक्ते सहयुक्ते अप्रधाने नाम आगमनक्रियायां द्वौ कर्तारौ, पुत्रोऽपि कर्ता पिता अपि कर्ता, किन्तु आगतः इत्युक्ते झटिति कः इत्युक्ते पिता इति आगमनक्रियायां प्रधानकर्ता भवति पिता, अप्रधानकर्ता भवति पुत्र इति हेतोः अप्रधाने तृतीया, सहयुक्ते अप्रधाने तृतीया इति पुत्रेण स आगतः पिता इत्यादौ साहित्यप्रतियोगिनि पुत्रे उभयोः अत्र साहित्यं वर्तते, पितुः पुत्रस्य च। तत्र साहित्यप्रतियोगी यः पुत्रः तस्मिन् पुत्रे लौकिकं प्राधान्यं वर्तते। पुत्रस्य यत् क्रियान्वयित्वं तदभावरूपं यदप्राधान्यम् इत्येव अर्थः। पितुरेव साक्षात् क्रियान्वयः, पुत्रस्य तदन्वयस्तु अर्थः। एवं गुणे जातौ च। अत्र सहयुक्ते अप्रधाने इति सूत्रे अत्र कुत्र अस्य सूत्रस्य प्रवृत्तिः इति चिन्ताय पुत्रेण सागतः पिता द्रव्यविषये, एवं पुत्रेण सह स्थूलः पिता गुणविषये, पुत्रेण सह पितुर्गौः जातिविषये इत्येवं रीत्या द्रव्यविषये गुणविषये जातौ च तत्र तृतीया भक्तिः प्रवर्तते। साहित्यं त्रिविधम् इत्यत्र उक्तम्। अत्र सर्वत्र तदधीनरूपम् अप्राधान्यं प्रतीयते। अत एव अप्राधान्यं तृतीया भक्तन्तं यत् पदं सहयुक्ते अप्रधान्य सूत्रेण तृतीया भक्तिर्विधीयते। अत एव लोके पश्यन्तु, चैत्रेण सह मैत्रेण अनुगन्तव्यम् इत्युक्ते मैत्रस्य दुःखं दृश्यते। भोः चैत्रः आगमिष्यति किल, तेन सह मैत्रोऽप्यागच्छतु इत्युक्ते चैत्रः आयास्यति किल तेन सह अयमप्यायाति इत्युक्ते लौकिकम् अर्थं यदि वयं किञ्चित् सूक्ष्मतया द्रक्ष्यामश्चेत् चैत्रस्य प्राधान्यं नाम
ಚೈತ್ರೇಣ ಸಹ ಮೈತ್ರಸ್ಯಾಪ್ಯಾಗಮನಮಿತ್ಯುಕ್ತೆ ಲೋಕೆ ಏವಂ ರೀತ್ಯ ಮೈತ್ರಸ್ಯ ದುಃಖಂ ದೃಶ್ಯತೆ. ಲೌಕಿಕಂ ಅಪ್ರಾಧಾನ್ಯಂ ಆತ್ಮನಃ ಅನುಸಂಧಾಯ ಸಹ ದುಃಖಿತಃ ಭವತಿ. ವಸ್ತುತಃ ಚೈತ್ರೇಣ ಸಹ ಮೈತ್ರೇಣ ಅನುಗಂತವ್ಯಮಿತ್ಯುಕ್ತೆ ವಸ್ತುತಃ ದುಃಖಸ್ಯ ಅವಶ್ಯಕತಾ ನಾಸ್ತಿ. ಕಿಂತು ಲೌಕಿಕಂ ಅಪ್ರಾಧಾನ್ಯಂ ಆತ್ಮನಃ ಅನುಸಂಧಾಯ ಇತ್ತಂ ಪೂರ್ವಾದೇಃ ನಮ ಪೂರ್ವಕಾಯಃ ಇತ್ಯತ್ರ ಕುಮಾರ್ಯಾಶ್ಚ ಕುಮಾರಿ ಶ್ರುತ ಇತ್ಯತ್ರ ಚ ಲೌಕಿಕಂ ಅಪ್ರಾಧಾನ್ಯಂ ಸಿದ್ಧಂ ರಾಜಕುಮಾರಂ ಶ್ರುತ ಇತ್ಯತ್ರ ಪ್ರಕೃತೇಪಿ ದ್ವಿತೀಯಾಂತಂ ಶ್ರಿತಾದ್ಯಧೀನಂ ತಂ ವಿನಾ ಸಮಾಸ ಘಟಕತ್ವಾತ್. ಶ್ರಿತಾದಿಕಂ ತು ತಂ ವಿನಾ ಸಮಾಸಾಂತರೆ ಘಟಕಮಿತಿ ದ್ವಿತೀಯಾಂತಸ್ಯ ಶ್ರಿತಾದ್ಯಧೀನತಾ. ಏವಂ ಅನ್ಯತ್ರಾಪ್ಯೋಹ್ಯಂ ಯಸ್ಯ ಶಬ್ದಸ್ಯ ಸಮಾಸವಿಧೌ ಯತ್ ಪ್ರಥಮಾ ನಿರ್ದಿಷ್ಟಂ ತಂ ಪ್ರತಿ ತದುಪಸರ್ಜನಮಿತಿ ವಕ್ತವ್ಯಂ ಇತಿ ವಾರ್ತಿಕ ಪ್ರತ್ಯಾಖ್ಯಾನಾಯ ತದ್ಭಾಷ್ಯ ಪ್ರವೃತ್ತೇಃ. ನಮ ತತ್ರ ಏತಾದೃಶಂ ದೀರ್ಘಂ ಲಕ್ಷಣಂ ನ ವಕ್ತವ್ಯಮೇವ ಯಸ್ಯ ಶಬ್ದಸ್ಯ ಸಮಾಸವಿಧೌ ಯತ್ ಪ್ರಥಮಾ ನಿರ್ದಿಷ್ಟಂ ತಂ ಪ್ರತಿ ತದುಪಸರ್ಜನಮಿತಿ ವಕ್ತವ್ಯಂ ಇತಿ ನಮ ರಾಜಕುಮಾರಿ ಶ್ರುತಃ ಇತ್ಯತ್ರ ಕುಮಾರಿ ಇತ್ಯಾದೀನಾಂ ಶಬ್ದಾನುಪಸರ್ಜಸಂಜ್ಞಾವಾರಣಾರ್ಥಂ ಇದಂ ವಾಕ್ಯಂ ವಾರ್ತಿಕಾರೈಃ ಉಕ್ತಂ. ಕಿಂತು ಏತದ್ವಾರ್ತಿಕ ಪ್ರತ್ಯಾಖ್ಯಾನಾಯ ಇದಂ ಭಾಷ್ಯಂ ಪ್ರವೃತ್ತಂ. ಭಾಷ್ಯೇಪಿ ಯಂ ಶಬ್ದಂ ಪ್ರತಿ ಯತ್ ಪ್ರಥಮಾ ನಿರ್ದಿಷ್ಟಂ ಅಪ್ರಧಾನಂ ತಂ ಶಬ್ದಂ ಪ್ರತಿ ತತ್ ಪ್ರಥಮಾ ನಿರ್ದಿಷ್ಟವಾಚ್ಯಂ ಪದಂ ಉಪಸರ್ಜನಂ ಇತ್ಯರ್ಥಸ್ಯೈವ ಔಚಿತ್ಯಾತ್. ಅತಯೇವ ಯಂ ಯತ್ ಇತಿ ಭಿನ್ನಲಿಂಗ ನಿರ್ದೇಶ. ಅತ್ರ ಭಾಷ್ಯಕಾರಣಂ ಪಂಕ್ತಿಂ ಪಶ್ಯಂತು. ಯಂ ಶಬ್ದಂ ಪ್ರತಿ ಯಂ ಯಚ್ಛಬ್ದಃ ದ್ವಿತೀಯ ಭಕ್ತಿ ಏಕವಚನಾಂತಃ ಪುಂಸಿ. ಯತ್ ಪ್ರಥಮಾ ನಿರ್ದಿಷ್ಟಂ ಯಚ್ಛಬ್ದಃ ತತ್ರ ಪ್ರಥಮ ಭಕ್ತ್ಯಾಂತಃ ನಪುಂಸಕೆ ಯಮ್ಮು ಯತ್. ಅತಯೇವ ಯಂ ಯತ್ ಇತಿ ಭಿನ್ನಲಿಂಗ ನಿರ್ದೇಶಃ. ಪ್ರಕೃತೆ ನಮ ರಾಜಕುಮಾರಿ ಶ್ರುತಃ ಇತ್ಯತ್ರ ದ್ವಿತೀಯಾಂತಂ ಪದಂ ಕುಮಾರಿ ಇತ್ಯಾದಿ. ಶ್ರಿತಾಧೀನಂ ತಂ ವಿನಾ ನಮ ಶ್ರಿತಾದಿಕಂ ವಿನಾ ಸಮಾಸ ಅಘಟಕತ್ವಾತ್ ದ್ವಿತೀಯಾಂತಸ್ಯ ಸಮಾಸ ಘಟಕತ್ವಾಭಾವಾತ್ ತಥಾ ಸೂತ್ರಾರಂಭಃ ಇತ್ಯರ್ಥಃ. ಶ್ರಿತಾದಿಕಂತೂ ತಂ ವಿನಾಪಿ ನಮ ದ್ವಿತೀಯಾಂತಂ ವಿನಾಪಿ ಸಮಾಸಾಂತರೆ ನಮ ಪರಮಶ್ಚಾಸೌ ಶ್ರಿತಶ್ಚ ಇತಿ ಕರ್ಮಧಾರೆ ಘಟಕಮಿತಿ ದ್ವಿತೀಯಾಂತಸ್ಯ ಲೌಕಿಕ ಅಪ್ರಧಾನಸ್ಯ ಕುಮಾರ್ಯಾದೇಃ ಶ್ರಿತಾಧೀನತಾ. ಏವಂ ಪೂರ್ವಾದೇಃ ನಮ ಪೂರ್ವಕಾಯಃ ಇತ್ಯತ್ರ ಪೂರ್ವಾದೇಃ ಅಪ್ರಾಧಾನ್ಯಂ ಅನ್ಯತ್ರಾಪಿ ಪೂರ್ವಕಾಯಃ ಇತ್ಯಾದಾವಪಿ ಊಹ್ಯಂ. ಅನ್ಯತ್ರಾಪಿ ಇತ್ಯುಕ್ತೆ ಪೂರ್ವಕಾಯ ಇತ್ಯಾದಿ ಊಹ್ಯಂ. ಯಸ್ಯ ಶಬ್ದಸ್ಯ ಸಮಾಸವಿಧೌ ಯತ್ ಪ್ರಥಮಾ ನಿರ್ದಿಷ್ಟಂ ತಂ ಪ್ರತಿ ತದುಪಸರ್ಜನಮಿತಿ ವಾರ್ತಿಕ ಪ್ರತ್ಯಾಖ್ಯಾನಾಯ ಪೂರ್ವೋಕ್ತಂ ಭಾಷ್ಯಂ ಪ್ರವೃತ್ತಂ. ಯಂ ಶಬ್ದಂ ಪ್ರತಿ ನಮ ಶ್ರಿತಾದಿಕಂ ಶಬ್ದಂ ಪ್ರತಿ ಯತ್ ಕೃಷ್ಣಾದಿಪದಂ ಅಪ್ರಧಾನಂ ತಂ ಪ್ರತಿ ಶ್ರಿತಾದಿಕಂ ಪ್ರತಿ ತತ್ ಪ್ರಥಮಾ ನಿರ್ದಿಷ್ಟಪದವಾಚ್ಯಂ ಪದಂ ಕೃಷ್ಣಂ ಇತಿ ಪದಂ ಉಪಸರ್ಜನಂ. ಅನೇನ ಭಾಷ್ಯೇಣ ಶಬ್ದಗತ ಅಪ್ರಾಧಾನ್ಯಾಶ್ರಯಣಂ ಸ್ಪಷ್ಟಮೇವ ಲಭ್ಯತೆ. ಅಪ್ರಾಧಾನ್ಯಂ ದ್ವಿವಿಧಂ ಭೋಃ. ಕಥಂ ಆರ್ಥಂ ಅಪ್ರಾಧಾನ್ಯಂ ಶಾಬ್ದಂ ಅಪ್ರಾಧಾನ್ಯಂ. एवं प्राधान्यमपि शाब्दं प्राधान्यम् आर्थं मंजूषयं स्पष्टमिदं वर्तते. न तु अर्थगत अप्राधान्याश्रयणम् इति भावः. अतएव यम्मु यत् इति भिन्नलिंग निर्देशः कृतः. शास्त्रीय प्राधान्यग्रहणे नपुंसकेन निर्दिशेत् इति. अनन्तरं तर्हि बहुव्रीहौ तु एकविभक्ति इत्येव उपसर्जनम् इत्यनुपदमेव स्फुटी भविष्यति. बहुव्रीः समासे तु प्रथमा निर्दिष्टं समाससृजनसूत्रेण इति न. किं तर्हि अग्रे एकविभक्तिचापूर्णिपात इति सूत्रं तेन इत्यर्थः. अन्वर्थत्वविरोधात् न अनेन इति भाष्यसिद्धान्त इति बोध्यं. यत्तु अर्थगत अप्राधान्येन अर्थवत्वेपि पूर्वकायादौ न दोषः. अन्वर्थसंज्ञा हि यत्र सः अर्थः संभवति तत्र प्रवृत्तिनिमित्तापेक्षा प्रवर्तते. अन्यत्र तु विधानसामर्थ्यात् तन्निरपेक्षा. यथा स्वादीनां कर्मप्रवचनीयत्वमिति
प्रथमानिर्देश सामर्थ्यात् पूर्वादीनां प्रवर्तते इति तन्न निर्विभक्तिकस्य उच्चारण असंभवेन तत्सामर्थ्यायोगात् प्राथम्यात् अन्वितार्थकत्व अलघुत्वाच्च प्रथमैव उच्चार्यते इत्यस्य वक्तुं शक्यत्वात् इत्यलम् इति शेखरकारणं पंक्तिः। इदानीं नागेशोपाध्यायनं पंक्तीनाम् आश्रयः। अत्र प्रश्नः बहुव्रीहि समासे चित्रगुः नाम चित्राः गावः यस्य सः इति विग्रहे चित्रगुः इति सिद्ध्यते। अत्र उपसर्जनत्वं वक्तुं न शक्यते इति। कुतः? सूत्रं कथं वर्तते? प्रथमानिर्दिष्टं समासोपसर्जनम् इति। यदि अन्यदेकं पदम् अन्यविभक्त्यन्तं भवति चेत् तदानीं तद्व्यावृत्तं भविष्यति प्रथमान्तस्य उपसर्जनसंज्ञा। यथा द्वितीया श्रितात् इत्यादि सूत्रे द्वितीया इति पदं प्रथमान्तं, श्रितात् इति पदं तृतीयान्तं वर्तते। एवं तृतीया तत्कृतार्थेन गुणवचनेन तृतीया इति पदं प्रथमान्तम्, अन्यत् पदं वर्तते तत्र तृतीयान्तम् इति। चतुर्थी एवमेव चतुर्थी तदर्थार्थ बलिहित सुखरक्षते हि चतुर्थी इति पदं प्रथमान्तं, बलिहित इत्यादि पदं तृतीयान्तम्। अतः तयोर्द्वयोर्मध्ये यत् प्रथमाविभक्त्यन्तं तस्य उपसर्जनसंज्ञा इति तत्र सर्वत्र वक्तुं शक्यते। बहुव्रीहि समासे तु प्रथमान्तयोरेव तत्र समासः उक्तः। चित्राः प्रथमान्तं, गावः प्रथमान्तं, यस्य सः। अतः अत्र कथम् इति चेत् समाधानम् अप्रधानम् उपसर्जनम् इति अन्वर्थत्वविरोधात् न अनेन उपसर्जनत्वं। भोः तव प्रश्नः समीचीनः। अनेन सूत्रेण अत्र उपसर्जनसंज्ञा नास्ति, किन्तु एकविभक्तिचापोरिणिपाते इति अग्रे सूत्रं समायास्यति। विग्रहे यत् नीतविभक्तिपदं तस्य उपसर्जनसंज्ञा इति तेन सूत्रेण इत्यर्थः। पुनः प्रश्नः एकविभक्ति इत्यत्र विग्रहगतनियतविभक्तेरेव तत्र विवक्षा भवति। विग्रहे च द्वयोरपि प्रथमान्ततया चित्राः प्रथमान्तम् एवं गावः प्रथमान्तम् उभयत्रापि उपसर्जनत्वापत्तिः, उभयत्र उपसर्जनसंज्ञा स्यात्। पुनरपि दोषः। समाधान उच्यते समासगतनियतविभक्त्यैव उपसर्जनत्वम् इति व्यवस्थया न दोषः। अतः इदानीं विग्रहवाक्ये इति नास्ति, समासगतनीतविभक्ति उपसर्जन इति व्यवस्था क्रियते, न तु विग्रहगतनीतविभक्त्यापेक्षातोर्दोषः नास्ति। अत्र केचित् अन्वर्थत्वेपि नाम अप्रधानार्थकत्वेपि अर्थगताप्राधान्येन नाम प्रकारतादिस्वरूपाप्राधान्याश्रयणेन पूर्वपदार्थस्य विशेषतया निरुक्ताप्राधान्यस्य तत्र अभावेपि पूर्वकायादौ नाम पूर्वकायः अर्धपिप्पली इत्यादौ न दोषः नाम पूर्णिपात अनापत्तिः इति दोषः नास्ति। अन्वर्थसंज्ञा हि कुत्र प्रवर्तते इत्युक्ते यत्र सः अर्थः सम्भवति तत्र प्रवृत्तिनिमित्तापेक्षा वर्तते। अन्यत्र नाम यत्र विशेषणत्वादिरूपाप्राधान्यलक्षणः सः अर्थः न सम्भवति तत्र पूर्वकायादौ। विधानसामर्थ्यात् इति शेखरकारस्य पंक्तिः नाम प्रथमानिर्देशसामर्थ्यात् इत्यर्थः। तन्निरपेक्षा इत्युक्ते विशेषणत्वादिरूपलौकिक अप्राधान्यनिरपेक्षा। तद्यथा तद् दृष्टान्तः दत्तः। कर्मप्रवचनीय संज्ञा वर्तते। कर्मप्रवचनी इत्यत्र कथम् अर्थः इत्युक्ते कर्म इत्युक्ते क्रियां प्रोक्तवन्तः। कर्म प्रवचनीयः, कर्म क्रियां प्रवचनीयाः प्रोक्तवन्तः इत्येवम् अन्वर्थयोगाभावेपि सु अति इत्यादीनां कर्मप्रवचनीय संज्ञा तत्र उक्ता। नाम सुः पूजायाम् अतिरिक्तकर्मणे च इत्यादिभिः सूत्रैः तत्र सु अति इत्यादीनां कर्मप्रवचनीय संज्ञा उक्ता। कथम् इत्युक्ते क्रियां प्रोक्तवन्तः इति अन्वर्थयोगाभावेपि सः अर्थः तत्र उक्तः तद्वत् प्रकृतेऽपि इति। इत्थम् अर्थगतलौकिकाप्राधान्याभिप्रायेण व्यवस्था कैश्चित् प्रदर्शिता।
अयमत्र सिद्धान्तः। अपदन्न प्रयुञ्जीत इति नियमः अस्ति। तेन नियमेन विभक्तिरहितस्य उच्चारणासम्भवेन विधानसामर्थ्यात् इति वक्तुं न शक्यते एव। पूर्वं विधानसामर्थ्यात् नाम प्रथमानिर्देशसामर्थ्यात् इत्युक्तं, तथा वक्तुं न शक्यते। प्राथम्यात् नाम सौजसमोट् इत्यत्र लघुत्वात् प्रथमायाः एव औचित्यम् इत्येवं रीत्या प्रथमानिर्दिष्टमिति सूत्रार्थस्य विवरणं जातम्। अनया रीत्या अस्मिन् पाठे अव्ययविभक्ति इत्यादि सूत्रस्य लघुव्याख्यानम्, अव्ययम् इति योगविभागः भाष्यसम्मतः इति निरूपणं, प्रथमानिर्दिष्टमिति सूत्रे समासपदं समासविधायकशास्त्रपरमिति निरूपणं, राजकुमारीश्रितः इत्यत्र कुमारी शब्दस्य पूर्णनिपातापत्तिवारणं, पूर्वकायः इत्यदुपसर्जनत्वशङ्का तन्निराकरणं, प्रसङ्गात् सहयुक्ते अप्रधान इति सूत्रार्थस्य किञ्चिदेव परिशीलनं, बहुव्रीहौ चित्रगुह इत्यादौ एकविभक्तिचापूर्णनिपाते सूत्रेण उपसर्जनत्वमिति मत निराकरणम्, एवमाद्याः अंशाः अत्र विस्तरेण परिशीलिताः इति शम्।